पेज् नम्बर् 200. आगच्छतु, उपविशतु, पिबतु, खादतु, गृह्णातु, पश्यतु, सः उपविशति, भवान् उपविशतु, सा पठति, सः पठतु, रामः गच्छति, भास्करः गच्छतु, भक्तः नमति, बालकः नमतु, चित्रकारः लिखति, छात्रः लिखतु, कोकिलः गायति, गायकः गायतु, रमेशः क्रीडति, बालकृष्णः क्रीडतु, लता वदति, सीता वदतु, सा चिन्तयति, एषा चिन्तयतु, चोरः धावति, आरक्षकः धावतु, नर्तकः नृत्यति, नटः नृत्यतु, पिता रक्षति, पुत्रः रक्षतु, माता क्षालयति, भगिनी क्षालयतु, सा यच्छति, सः यच्छतु, अध्यक्षकः उपविशति, अतिथिः उपविशतु, सौचिकः सीव्यति, अम्बा सीव्यतु, सा प्रेषयति, भवती प्रेषयतु, पुत्री सम्पादयति, पुत्रः सम्पादयतु, गिरीशः धरति, निखिलः धरतु, सिंहः गर्जति, व्याघ्रः गर्जतु. ॐ तत्सत्.